కవచనే నమః కంఠోదరాయ నమః త్రిపురాంతకాయ నమః అయ్యప్ప ఇటు వచ్చి వైట్ ఎల్లో రెడ్ అట్లా భస్మోదోగ్రహాయ నమః పంచవక్తాయ నమః సదాశివాయ నమః విశ్వేశ్వరాయ నమః ఎల్లో రెడ్ వైట్ विश्वेश्वराय नमः वीरभद्राय नमः प्रजापतये नमः दुर्दक्षाय नमः गिरिजाय नमः गिरिशाय नमः भुजंगभूषणाय नमः भार्गवाय नमः गिरिध्वंसने नमः पुरिप्रियाय नमः पुराणमदये नमः भगवानेन्द्राय नमः मृत्याय नमः मोक्षधर्माय नमः जयद्वीवे नमः व्योमकेशाय नमः महासेनजनकाय नमः चारुक्राय नमः रुद्राय नमः भूतपतये नमः स्थाने नमः अनिकेताय नमः दिगंबराय नमः अष्टमूर्तये नमः अनागात्मने नमः स्वाध्याय नमः शुद्धविग्रहाय नमः खंडवासिने नमः वासविमोचनाय नमः मुरुडाय नमः अशुभदये नमः देवाय नमः महादेवाय नमः अव्यक्ताय नमः Om Namah Shivaya.